श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 30 सर्गः। मेघनादेन इन्द्रजिन्नाम प्राप्तिः। जिते महेन्द्रेति बले रावणस्य सुतेन वै प्रजापतिं पुरस्कृत्य ययुर्लङ्कां सुरास्तदा। तत्र रावणमासाद्य पुत्रभ्रातृभिरावृतम् अब्रवीद् गगने तिष्ठन् सामपूर्वं प्रजापतिः। वत्स रावण तुष्टोऽस्मि पुत्रस्य तव संयुगे। अहोस्य विक्रमौदार्यं तव तुल्योऽधिकोऽपि वा। जितं हि भवता सर्वं त्रैलोक्यं स्वेन तेजसा। कृता प्रतिज्ञा सफला प्रीतोऽस्मि स्वसुतेन वै। अयं च पुत्रोऽतिबलः तव रावणवीर्यवान्। जगतीन्द्रजिदित्येव परिख्यातो भविष्यति। बलवान् दुर्जयश्चैव भविष्यत्येव राक्षसः। यं समाश्रित्य ते राजन् स्थापितास्त्रिदशावसे। तन्मुच्यतां महाबाहो महेन्द्रः पाकशासनः। किञ्चास्य मोक्षणार्थाय प्रयच्छन्तु दिवौकसः। अथाब्रवीन्महातेजाः इन्द्रजित् समितिञ्जयः। अमरत्वम् अहं देवा वृणे यद्येषमुच्यते। चतुष्पदां खेचराणाम् अन्येषां च महौजसां। वृक्षगुल्मक्षुपलता तृणोपलमहीभृतां। सर्वेऽपि जन्तवोऽन्योन्यं भेतव्ये सति बिभ्यति। अतोऽत्र लोके सर्वेषां सर्वस्माच्च भवेद्भयम्। ततो ब्रवीन्महातेजाः मेघनादं प्रजापतिः। नास्ति सर्वामरत्वं हि कस्यचित् प्राणिनो भुवि। चतुष्पदः पक्षिणश्च भूतानां वा महौजसां। श्रुत्वा पितामहेनोक्तम् इन्द्रजित् प्रभुना व्ययम्। अथाब्रवीत् स तत्रस्थं मेघनादो महाबलः। श्रूयतां वा भवेत् सिद्धिः शतक्रतुविमोक्षणे। ममेष्टं नित्यसो हव्यैः मन्त्रैः सम्पूज्य पावकम्। सङ्ग्रामम् अवदत्तुं च शत्रुनिर्जयकाङ्क्षिणः। अश्वयुक्तो रथो मह्यम् उत्तिष्ठेत्तु विभावसो। ततस्तस्यामरतास्यान्मे एष मे निश्चयो वरः। तस्मिन् यज्ञसमाप्ते च जप्यहो मे विभावसौ। युध्येयं देवसङ्ग्रामे तदा मे स्याद्विनाशनम्। सर्वो हि तपसा देवा वृणोत्यमरतां पुमान्।
विक्रमेण मया त्वेतत् अमरत्वं प्रवर्तितम् एवमस्त्विदितं चाह वाक्यं देवः पितामहः मुक्तश्चेन्द्रजिताशक्रः गताश्च त्रिदिवं सुराः एतस्मिन्नन्तरे राम दीनो भ्रष्टामरद्युतिः इन्द्रश्चिन्तापरीतात्मा ध्यानतत्परतां गतः तं तु दृष्ट्वा तथा भूतं प्राह देवः प्रजापतिः शतक्रतो किमु पुरा करोति स्म सुदुष्करम् अमरेन्द्रमया बह्व्यः प्रजाः सृष्टास्तदा प्रभो एकवर्णाः समाभाषाः एकरूपाश्च सर्वशः तासां नास्ति विशेषो हि दर्शने लक्षणेऽपि वा ततोऽहमेकाग्रमनाः ताः प्रजाः पर्यचिन्तयम् सोऽहं तासां विशेषार्थं स्त्रियम् एकां विनिर्ममे यद्यत् प्रजानां प्रत्यङ्गं विशिष्टं तत्तदुद्धृतं ततो मया रूपगुणैः अहल्या स्त्री विनिर्मिता हलं नामेह वैरूप्यं हल्यं तत्प्रभवं भवेत् यस्मान्न विद्यते हल्यं तेनाहल्येति विश्रुता अहल्येति मया शक्रा तस्या नाम प्रवर्तितम् निर्मितायाञ्च देवेन्द्र तस्यां नार्यां सुरर्षभा भविष्यतीति कस्यैषा मम चिन्ता ततोऽभवत् त्वं तु शक्र तदा नारीं जानीषे मनसा प्रभो स्थानाधिकतया पत्नी ममैषेति पुरन्दरा सा मया न्यासभूता तु गौतमस्य महात्मनः न्यस्ता बहूनि वर्षाणि तेन निर्यातिता च ततस्तस्य परिज्ञाय मया स्थैर्यं महामुनेः ज्ञात्वा तपसि सिद्धिं च पत्न्यर्थं स्पर्शिता तदा स तया सह धर्मात्मा रमते स्म महामुनिः आसन्निराशा देवास्तु गौतमे दत्तया तया संक्रुद्धस्त्वं हि धर्मात्मन् गत्वा तस्याश्रमं मुनेः दृष्टवांश्च तदा तां स्त्रीं दीप्ताम् अग्निशिखामिव सा त्वया धर्षिता शक्र कामार्तेन समन्युना दृष्टस्त्वं च तदा तेन ह्याश्रमे परमर्षिणा ततः क्रुद्धेन तेनासि शप्तः परमतेजसा गतोऽसि येन देवेन्द्र दशाभागविपर्ययम् यस्मान्मे धर्षिता पत्नी त्वया वासव निर्भयं तस्मात् त्वं समरे राजन् शत्रुहस्तं गमिष्यसि अयं तु भावो दुर्बुद्धे यस्त्वयेह प्रवर्तितः
मानुषेष्वपि लोकेषु भविष्यति न संशयः। तत्रार्थं तस्य यः कर्ता त्वय्यर्थं निपतिष्यति न च ते स्थावरं स्थानं भविष्यति न संशयः। यश्च सुरेन्द्रः स्यात् ध्रुवः स न भविष्यति येष शापो मया मुक्तः इत्यसौ त्वां तदा ब्रवीत्। तां तु भार्यां स निर्भत्स्य सोऽब्रवीत् सुमहातपाः दुर्विनीते विनिध्वंस ममाश्रमसमीपतः। रूपयौवनसम्पन्ना यस्मात् त्वम् अनवस्थिता तस्माद्रूपवती लोके न त्वम् एका भविष्यति। रूपं च ते प्रजाः सर्वाः गमिष्यन्ति न संशयः यत्तदेकं समाश्रित्य विभ्रमोऽयम् उपस्थितः। तदा प्रभृति भूयिष्ठं प्रजारूपसमन्विताः सा तं प्रसादयामास महर्षिं गौतमं तदा। अज्ञानाद्धर्षितानाथ त्वद्रूपेण दिवौकसा न कामकाराद्विप्रश्रे प्रसादं कर्तुमर्हसि। अहल्यया त्वेव मुक्तः प्रत्युवाच स गौतमः उत्पत्स्यति महातेजाः इक्ष्वाकूणां महारथः। रामो नाम श्रुतो लोके वनं चाप्युपयास्यति ब्राह्मणार्थे महाबाहुः विष्णुर्मानुषविग्रहः। तं द्रक्ष्यसि यदा भद्रे ततः पूता भविष्यसि। स हि पावयितुं शक्तः त्वया यद्दुष्कृतं कृतं तस्यातिथ्यं च कृत्वा वै मत्समीपं गमिष्यसि। वत्स्यसि त्वं मया सार्धं तदा हि वरवर्णिनि। एवमुक्त्वा स विप्रर्षिः आजगाम स्वमाश्रमम्। तपश्चचार सुमहत् सा पत्नी ब्रह्मवादिनः। शापोत्सर्गाद्धितस्येदं मुनेः सर्वम् उपस्थितं तत्स्मरत्वं महाबाहो दुष्कृतं यत् त्वया कृतम्। तेन त्वं ग्रहणं शत्रोः यातो नान्येन वासव। शीघ्रं वै यजयज्ञं त्वं वैष्णवं सुसमाहितः। पावितस्तेन यज्ञेन यास्यसे त्रिदिवं ततः। पुत्रश्च तव देवेन्द्र न विनष्टो महारणे नीतः सन्निहितश्चैव आर्यकेण महोदधौ। एतच्छ्रुत्वा महेन्द्रस्तु यज्ञमिष्ट्वा च वैष्णवं पुनः त्रिदिवमाक्रामत् अन्वशासच्च देवराट्। एतदिन्द्रजितो नाम बलं यत् कीर्तितं मया निर्जितस्तेन देवेन्द्रः प्राणिनोऽन्ये तु किं पुनः। आश्चर्यमिति रामश्च
लक्ष्मणश्चाब्रवीत् तदा अगस्त्यवचनं श्रुत्वा वानरा राक्षसास्तदा। विभीषणस्तु रामस्य पार्श्वस्थो वाक्यमब्रवीत् आश्चर्यं स्मारितोऽस्म्यद्य यत्तद्दृष्टं पुरातनम्। अगस्त्यं त्वब्रवीद् रामः सत्यं एतच्छ्रुतं च मे। एवं रामसमुद्भूतः रावणो लोककण्टकः। सपुत्रो येन संग्रामे जितः शक्रः सुरेश्वरः। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 30 सर्गः।